नियतिकृत नियम रहितां ह्लादैकमयीमनन्य परतंत्रां नवरस रुचिरां निर्मितिमादधति भारती कवेर्जयति। पूर्वम् उत्प्रेक्षालंकारस्य विषये विचारितम्। अग्रे क्रमः वर्तते रूपकालंकारस्य। तत्र रूपकालंकारस्य लक्षणं क्रियते तद्रूपकम् अभेदो यः उपमानोपमेययोः। अत्र रूपकम् इति लक्ष्य निर्देशः वर्तते। अभेदः इति लक्षणस्य निर्देशः। यः अभेदः भवति स अभेदः रूपकम् उच्यते। यः अभेदः तद्रूपकम्। अत्र तद् इति सर्वनाम्ना उद्देश्य भूतस्य अभेद पदार्थस्य विधेय भूतस्य रूपकस्य च अभेदः प्रतिपाद्यते। तदिति सर्वनाम्ना उद्दिश्यमान प्रतिनिर्दिश्यमानयोः ऐक्यम् आपादयन्ति सर्वनामानि पर्यायेन तल्लिंगम् उपाददते इति सिद्धान्तात्। तत् इति रूपकम् इति नपुंसकम्, अतः तद् इति पदं विधेयलिंगकं वर्तते। विधेयानुसारेण रूपकम् इति विधेयं वर्तते, लक्ष्यं वर्तते। तदनुसारेण यत्र तद् इति नपुंसकलिंगम् अस्ति। अस्तु, यः अभेदः भवति तद् रूपकम्। तर्हि कयोः अभेदः? तो उपमानोपमेययोः। उपमानस्य उपमेयस्य यः अभेदः सो भेदः एव रूपकं कथ्यते। रूपक शब्देन निगद्यते। उपमानं भिन्नम् उपमेयम् अपि भिन्नं भवति। तर्हि तयोः वास्तवः अभेदः कथं भवितुम् अर्हति इति प्रश्नः भवति। अतः अभेद शब्दस्य अत्र आरोपितः अभेदः इति अर्थः स्वीकरणीयः। अभेदारोपः यत्र भवति, भेदः यत्र वास्तवः, अभेदः तत्र काल्पनिकः वर्ण्यते। अतः अभेदः इति
तादात्म्यं वक्तुं शक्यते। भेदघटितं तादात्म्यं भवति। भेदः अपि भवति अभेदः अपि भवति। तर्हि उपमानोपमेययोः तादात्म्यम् आरोपितः अभेदः रूपकं वर्तते। रूप के उपमेये उपमानस्य अभेदः आरोपितः भवति। यदि उच्यते मुखं चन्द्रः, अत्र मुखम इत्यत्रापि प्रातिपदिकार्थे प्रथमा वर्तते। चन्द्रः इत्यत्रापि प्रातिपदिकार्थे प्रथमा। अत्र मुखचन्द्ररूपौ द्वौ प्रातिपदिकार्थौ स्तः। तद्वयोः प्रातिपदिकार्थयोः अभेदः सम्बन्धः तादात्म्यरूपः अभेदः सम्बन्धः भेदाभेदघटितः स्वीक्रियते। नामार्थयोः अभेदातिरिक्त सम्बन्धः अव्युत्पन्नः इति कश्चन नियमः अस्ति। तत्र उपमान पदार्थः चन्द्रः अभेदेन तादृशेन मुखे उपमेये विशेषणं भवति। अतः चन्द्राभिन्नं मुखम् इति शाब्द बोधः अन्वय बोधः अभिधया भवति, किंतु स प्रमाणान् प्रत्यक्षादि प्रमाणेन बाधितः भवति। अतः अन्वय बाधात् अत्र लक्षणा प्रवर्तते। तर्हि उपमान बोधकं पदं यथा चंद्रपदं लक्षणया स्वार्थ सदृशम अर्थम बोधयति। तर्हि चंद्र शब्दात् लक्षणया चंद्र सदृश रूपस्य अर्थस्य उपस्थितिः भवति। तदा चंद्र सदृशः इति एकः प्रातिपदिकार्थः लक्षणया उपस्थितः भवति। स एव अभेदेन तत्र विशेषणं भवति। मुखे उपमेये विशेषणं भवति। अतः लक्षण प्रयोज्यः शाब्दबोधः यत्र भवति चंद्र सदृशाभिन्नं मुखम्। अयं बोधः वास्तवः। अतः भेदः अत्र वास्तवः वर्तते, अभेदः तत्र आरोपितः कल्पितः भवति। एतादृशे स्थले सारोपालक्षणा स्वीक्रियते। सारोपालक्षणा एव
रूपकालंकारस्य बीजं भवति। तत्रापि गौणी सारोपा सादृश्य मूला सादृश्य संबंध हेतुका या भवति लक्षणा। काव्य प्रकाशकार मते शक्य संबंधः लक्षणा नास्ति, स शक्य संबंधः लक्षणायाः कारणम् उक्तं वर्तते। मुख्यार्थबाधे तद्योगे इत्यत्र तद्योग इति शब्देन लक्षणा व्यापारस्य निमित्तत्वं भवति। तो सादृश्य संबंध हेतुका एषा वर्तते लक्षणा। अत्र विषयीबोधकं पदम् उपमानबोधकं पदं वर्तते चंद्रः। विषय शब्देन विवक्षितः अत्र मुखरूपः अर्थः वर्तते। तब विषयबोधकस्य मुखशब्दस्य विषयीबोधकस्य चंद्रशब्दस्य च उभयोः अत्र उपादानं वर्तते। अतः सारूपालक्षणा। अत्र सा लक्षणा प्रयोजनवती भवति। तत्र लक्षणायाः प्रयोजनं वर्तते वर्णनीये मुखादौ तादृप्यस्य प्रत्ययः तादृप्यबोधनम्। तादृप्यम नाम किम अस्ति? उपमानतावच्छेदकं तादृप्यम उच्यते। तो मुखम चंद्रः इत्यत्र उपमानतावच्छेदकं चंद्रत्वम् अस्ति। तस्य चंद्रत्वस्य प्रतीतिः तेन चंद्रत्व व्याप्याः ये आह्लादकत्वादयः धर्माः सन्ति ते प्रतीयन्ते मुखे। तादृप्यम नाम उपमानतायाः अवच्छेदकभूतः धर्मः इति एकः पक्षः वर्तते। अपरः पक्षः वर्तते उपमानतावच्छेदक व्याप्यः चंद्रगतः एव आह्लादकत्वादि धर्मः तादृप्यं वर्तते। तस्य प्रत्ययः बोधः अत्र वक्तुः विवक्षितः भवति। चंद्रे ये सन्ति आह्लादकत्वादयः गुणाः ते एव मुखे सन्ति इति बोधयितुं लक्षणया शब्दः प्रयोगः क्रियते। स बोधः व्यञ्जनया भवति। त एतद् भवतु नाम उपमानतावच्छेदकं तादृप्यं भवतु अथवा उपमानतावच्छेदक नियतः यः धर्मः चंद्रवृत्तिः यः वर्तते धर्मः आह्लादकत्वादि तत्तादृप्यं भवतु इति द्विविधः विचारः रसगंगाधरे कृतः अस्ति। एवं अत्र लक्षणायाः प्रवृत्तिः भवति। चंद्रपदेनैव चंद्ररूपस्य अर्थस्य
चंद्र सदृश रूपस्य च अर्थस्य प्रतीति भवति, किंतु चंद्र शब्दे व्यापारः भिन्नः भवति। चंद्र रूपार्थ प्रतिपादने अभिधा, चंद्र सदृश रूपार्थ प्रतिपादने लक्षणा। एवं चंद्र रूपः जः एकः शब्दः तेन शब्देन द्वयोः अर्थयोः बोध्यत्वात् अत्र व्यंजना प्रवर्तते। द्वयोः अर्थयोः यत्र एक शब्दोपात्तत्वं भवति, एक शब्द बोध्यत्वं भवति, तत्र व्यंजना प्रवर्तते इति आलंकारिक सिद्धान्तः रसगंगाधरे प्रतिपादितः अस्ति। अधिकम् अत्र न उच्यते। तर्हि अत्र उपमानोपमेययोः अभेदः। तर्हि उपमान प्रतियोगिकः उपमेयानुयोगिकः यः अभेदः स रूपकं वर्तते। अभेद शब्देन तादात्म्यं यत्र विवक्षितम् अस्ति, अयम् अभेदः यः वर्तते सः अभेदः कवि प्रतिभा विषयत्वेन चमत्कारी एव ग्राह्यः, न तु लोके गौरवाहिकः अयं पुरुषः गर्दभः इत्यादि स्थले अभेदस्तु भवति, किंतु स चमत्कारी नास्ति। अतः उपस्कारकः चमत्कारी यः अभेदः इति अलंकार प्रसंगादेव तद्विशेषणं प्राप्नोति। तर्हि अत्र लक्षणं पर्यवसन्नम् उपमानस्य उपमेये यह चमत्कारी अभेदः वर्तते स सोऽभेदः रूपकम् उच्यते। यद्यपि उपमानोपमेययोः अभेदः अतिशयोक्त्यलंकारेऽपि भवति, किंतु अतिशयोक्त्यलंकारे केवलस्य उपमानस्यैव प्रयोगः भवति, उपमेयवाचकस्य पदस्य प्रयोगः न भवति। यथा प्रासादे कस्याश्चित् मुखं वर्तते, किंतु कश्चित् वदति प्रासादे चंद्रः वर्तते, तो अत्र अतिशयोक्ति ही क्रियते, अतिशयोक्ति ही मन्यते। तो तत्र रूपकस्य अतिव्याप्ति ही न स्यात्। अतएव द्वयोः उपादानं यत्र कृतं वर्तते, अतः अतिशयोक्तौ अतिव्याप्ति ही न भवति। अपहनुत्यलंकारे यद्यपि उपमानोपमेययोः
अभेदः वर्ण्यते, किंतु तत्र उपमेयस्य निषेधः भवति कि इदं मुखं नास्ति, अयं पदार्थः मुखं न अपितु चंद्रः, त अयं पदार्थः चंद्राभिन्नः। तो निषिध्यमानः स भवति तत्र अभेदः, तत्र निषेधः चमत्कारी भवति अपहनुत्यलंकारे, अतः तत्र न अतिव्याप्ति भवति। एवं भ्रांतिमान अलंकारः यः तत्रापि अभेदः भवति, किंतु सो भेदः दोषजन्यः भवति। अत्र तु आहार्य रूपः स अभेदः भवति। एवं अनेके विचाराः सन्ति, अत्र विशेष तत्र विशेष रूपेण न गम्यते, सामान्येन अग्रे विचार्यते। तो तद्रूपकमभेदो यः उपमानोपमेययोः, अस्य परिष्कृतं लक्षणं रसगंगाधरे लभ्यते, यत्र उक्तं वर्तते उपमेयतावच्छेदक पुरस्कारेण उपमानतावच्छेदक पुरस्कारेण उपमेये शब्दात् निश्चीयमानम् उपमानतादात्म्यम् रूपकम् उच्यते। एवं अभेद शब्दस्य तादात्म्य रूपेण व्याख्यानं तेन कृतम्। एवं उपमानस्य उपमेये वर्ण्यमानः यः चमत्कारी अभेदः वर्तते तद्रूपकम् उच्यते। इदं रूपकम्, रूपकालंकारः त्रिधा भवति। सांगम, निरंगम, परंपरितम च। तत्र सांगम किं वर्तते, निरंगम किं वर्तते, परंपरितम च किं वर्तते इति यथा प्रसंगम उदाहरणानुसारेण उदाहरणक्रमेण प्रतिपाद्यते। तत्र पूर्वं सांगम रूपकम् अंगैः सह वर्तते इति सांगम। यत्र उपमेये स्वकीयैः अंगैः सह उपमानस्य अभेदः आरोप्यते, तद्रूपकं सांगम भवति। किंतु यत्र उपमेये केवलस्य अंगिनः अवयविनः उपमानस्य एव अभेदः वर्णितः भवति, तत्र निरंगम रूपकम् उच्यते। परंपरितम रूपकम् यदस्ति, यत्र एकस्मिन् उपमेये कस्यचन उपमानस्य आरोपः
अन्यस्मिन् उपमेये अन्यस्य उपमानस्य आरोपस्य अभेदारोपस्य कारणं भवति तद्रूपकं परम्परितम् उच्यते। इदानीं सांगं पश्यामः। इदं सांगम रूपं वर्तते तद्विधा भवति। समस्त वस्तु विषयम् एक देश विवर्ती च। तत्र समस्त वस्तु विषयं किं वर्तते? तत्समस्त वस्तु विषयं श्रौताः आरोपिताः यदा यदा सर्वे आरोपिताः आरोपिताः आरोप्यमानाः उपमान पदार्थाः यत्र सर्वे उपमान पदार्थाः श्रौताः भवन्ति। श्रुत शब्देन अत्र शब्दः ग्राह्यः। तो श्रुतात् आगताः भवन्ति। शब्दतः आगताः अर्थात शब्देन बोधिताः यत्र सर्वे आरोप्यमानाः भवन्ति। सर्वे उपमान पदार्थाः यत्र प्रयुक्तैः शब्दैः एव बोधिताः भवन्ति। प्रयुक्तानां शब्दानां श्रवणमात्रेणैव तेषां शब्दानां वृत्त्या एव उपस्थापिताः यत्र सर्वे आरोपिताः भवन्ति। आरोप्यमानाः उपमान पदार्थाः भवन्ति। तद्रूपकं समस्त वस्तु विषयम् उच्यते। यथा वृत्तौ उक्तं वर्तते आरोप विषयाः। आरोप विषयाः सन्ति। आरोपः यत्र क्रियते अर्थात उपमेयभूताः पदार्थाः अत्र आरोप विषयाः इति शब्देन उक्ताः। तो आरोप विषयाः इव उपमेयभूताः पदार्थाः इव यत्र आरोप्यमानाः उपमान पदार्थाः यदा शब्दोपात्ताः शब्दैः एव बोधिताः भवन्ति तदा समस्तानि वस्तूनि संपूर्णानि उपमान रूपानि वस्तूनि यस्य रूपकस्य विषयः तत्समस्त वस्तु विषयम्। तत्समस्तानि वस्तूनि विषयः अस्य इति समस्त वस्तु विषयम् रूपकम् उच्यते। अत्र सर्वाणि उपमेयवाचकानि पदानि तु शब्देनैव बोधितानि प्रयुक्तेन शब्देनैव उपस्थाप्यानि भवन्ति। किंच आरोप विषयाः ये आरोपिताः आरोप्यमानाः ये सन्ति उपमान पदार्थाः ते अपि शब्दैः एव बोधिताः भवन्ति। अतः अत्र समस्त वस्तु विषय नामकं रूपकं भवति। इदम् उदाहरण दर्शनेन अधिकं स्फुटं भवति।
अत्र सूत्रे आरोपिताः इति बहुवचनं दत्तं। तत्र बहुवचनम् अविवक्षितं भवति। यत्र एकेनैव अंगेन विशिष्टम् अंगी उपमानम् आरोपितं भवति, तत्रापि सांगरूपकम् इष्टं वर्तते। अतः आरोपिताः इति बहुवचनस्य अविवक्षितत्वम् अत्र प्रतिपादितम् अस्ति। इदानीम् उदाहरणं सांगरूपकस्य यः भेदः समस्त वस्तु विषय रूपः, तस्य उदाहरणं ज्योत्स्ना भस्मच्छुरण धवला बिभ्रति तारकास्थिं न्यंतरधान व्यसन रसिका रात्रिकापालिकीयं द्वीपाद्वीपं भ्रमति दधति चंद्रमुद्राकपाले न्यस्तं सिद्धांजन परिमलं लांछनस्य छलेन। अत्र ज्योत्स्नी या वर्तते रात्रिः ज्योत्सनया अन्विता, अर्थात चांद्री पूर्ण चंद्राया रात्रिः वर्तते, पूर्णिमायाः रात्रिः तस्याः वर्णनं वर्तते। रात्रिः अत्र अस्ति उपमेया। तस्यां रात्रौ उपमान पदार्थः आरोपितः अस्ति कापालिकी पदार्थः। पद्यार्थः वर्तते भ्रमति, भ्रमणं करोति। भ्रमणं नाम किंचित फलम अनुद्दिश्य गमनम, कि अयम देशः मया गंतव्यः इति अविचार्य यत्र कुत्रापि गमनम त भ्रमति, भ्रमणं करोति। का भ्रमणं करोति? त इयम्। इयम् का वर्तते? त रात्रि कापालिकी। एषा जा रात्रिः वर्तते, ज्योत्स्नी या रात्रिः अस्ति, सा भ्रमति। सा कीदृशी अस्ति? सा का वर्तते? तर्हि अस्ति कापालिकी। तो रात्रिः एव कापालिकी, रात्रि कापालिकी। कापालिकी नाम एका योगिनी या हस्ते नरकपालं धारयति, सा कापालिकी। यह पुरुषः नरकपालं धारयति, औघड़ इत्यादि शब्देन विपदिश्यते। तर्हि कापालिकी या वर्तते, कपालधारिणी या वर्तते योगिनी, तो रात्रि ही एव कापालिकी, रात्रि रूपा या वर्तते कपालधारिणी योगिनी, सा भ्रमति। अत्र मयूरव्यंजकादिः समासः। तर्हि रात्रिः एव कापालिकी, रात्रि कापालिकी भ्रमति। अत्र रात्रौ कापालिक्याः
अभेदः अस्ति। विग्रहः यदा क्रियते तर्हि भवति रात्रिः कापालिकी। तो कापालिक्य भिन्ना रात्रिः इति बोधः जायते, अभेदः आरोपितः अस्ति। पश्चात् तु लक्षणया अथवा समासे विशिष्ट शक्त्या बोधः सादृश्यस्य बोधः भवतु नाम। तर्हि इयं रात्रि कापालिकी भ्रमति। तत् कापालिकी या भवति तस्याः अंगानि उच्यन्ते। उपमान भूता या वर्तते कापालिकी तस्याः कानि कानि अंगानि सन्ति तर्हि उच्यते सा कपाले अथवा संपूर्णे शरीरे सा भस्म धारयति, भस्म लेपनम करोति। तो एषा रात्रि रूपाया कापालिकी वर्तते। सास्ति ज्योत्स्ना भस्मत् क्षुरण धवला। ज्योत्स्ना चंद्रिका एव वर्तते भस्म। तो ज्योत्स्ना भस्म एवं ज्योत्स्ना भस्मनः यत् वर्तते क्षुरणम। क्षुरण शब्देन अत्र अंगलेपनम। तेन अंगलेपनेन ज्योत्स्ना रूपम यत् भस्म तदंगलेपनेन क्षुरणेन या वर्तते धवला, धवलवर्णा या वर्तते रात्रि कापालिकी। अत्र रात्रिः वर्णनीया अस्ति। पूर्णिमायाः रात्रिः वर्णनीया वर्तते। तत्र कापालिक्याः आरोपः। अतः पूर्णिमा रात्रौ ज्योत्स्ना भवति, चंद्रिका भवति, कौमुदी। सा उपमेय भूता वर्तते रात्रेः अंगत्वेन। सापि वर्णनीया अस्ति। तस्यां भस्मनः अभेदः अत्र आरोपितः वर्तते। ज्योत्स्ना एव भस्म, ज्योत्स्ना भस्म, मयूरव्यंजकादि समासः। तो मयूरव्यंजकादि समासः अस्ति। ज्योत्स्ना भस्म नः क्षुरणेन अंगलेपनेन धवला वर्तते। कापालिकी अस्थीनि धारयति। तर्हि तारकाः याः सन्ति, नक्षत्राणि यानि सन्ति तानि अस्थीनि सन्ति। तारकारूपाणि यानि सन्ति अस्थीनि तानि बिभ्रति। तो रात्र्याः अंगानि सन्ति तारकाः। रात्रौ तारकाः प्रकाशन्ते। कापालिक्याः अंगानि अस्थीनि। कापालिकी अस्थनां हारं धारयति, कुंडलं धारयति। मस्तकमालां धारयति, शेखरं धारयति। किंच अस्थनाम एव रशनाम कांचीं बिभ्रति, नूपुरं बिभ्रति। एवं वक्तुं शक्यते।
तत्तारकास्थीनि बिभ्रति पुनः सा कीदृशी अस्ति तो अंतर्धान व्यसन रसिका। अंतर्धानम तिरोधानम कापालिकी या भवति सा सिद्धिवशात् अंतर्हिता भवति न दृश्यते। अंतर्धान रूपम यत् वर्तते व्यसनम तत्र रसिका वर्तते। अंतर्धान रूपे व्यसने लग्ना अंतर्धान व्यसन प्रिया भवति। अंतर्धान रूपे व्यसने सा रात कापालिकी या वर्तते सा आनंदम अनुभवति। सा न दृश्यते। तिरस्करिणी विद्यया सा स्वयं न दृश्यते किंतु सा सर्वान् पश्यति। यथा अभिज्ञान शाकुंतले अप्सरा आगच्छति तिरस्करिणी विद्यया आत्मानं सा मिश्रकेशी आच्छादयति अंतर्हिता भवति। ताम दुष्यन्तादयः न पश्यन्ति किंतु सा सर्वान् पश्यति। तो अंतर्धानस्य व्यसनम यस्याः वर्तते अंतर्धान व्यसने या भवति रसिका कदाचित् अंतर्हिता भवति कदाचित् प्रकटितायपि भवति इत्यनेन ज्ञायते। तत् आविर्भाव तिरो कदाचित् आविर्भावं करोति कदाचित् तो आत्मानं तिरोधत्ते। ऐसा द्वीपात् द्वीपं भ्रमति। किम कथम भ्रमति दधति धारयन्ति एषा भ्रमति। किम धारयन्ति तर्हि सिद्धांजनम सिद्धः एकः कज्जलः भवति यस्य कज्जलस्य नेत्रे धारणेन कश्चित् तिरोहितः भवति। पुनः कज्जलस्य अपसारणेन प्रकटितः भवति। तस्सिद्धः यः वर्तते अंजनः स सिद्धांजन रूपः यः परिमलः वर्तते चूर्णः वर्तते तं चूर्णं दधति। तो सिद्धांजन परिमलम दधति धारयन्ति। कुत्र सा धारयति तो चंद्र मुद्रा कपाले। चंद्रः यः वर्तते रात्र्याः अंगभूतः। तो चंद्रः अपि कपालभूतः वर्तते कपालम् अस्ति। तो चंद्रः यः वर्तते असौ चंद्रः एव कपालभूतः। तत्र चंद्रमुद्रा कपाले। टीकाकारे लिख्यते यत् कापालिकी यदा दीक्षां गृह्णाति तदा यथा अन्यैः यज्ञोपवीतं धार्यते तथा तत्र दीक्षा काले हस्ते सा कपालधारणं करोति। आजीवनं सा कपालं धारयति।
तो चंद्र मुद्रा कपाले सिद्धांजनम परिवलम सिद्धांजन चूर्णम धारयन्ति तर्हि सिद्धांजन चूर्णम किं वर्तते तच्चंद्रः वर्तते कपालम तत्र यः कलंकः वर्तते तम कलंकम। तो लांछनस्य छलेन तत्र वस्तुतः लांछनम नास्ति कलंकः नास्ति अपितु वर्णयति कलंकस्य छलेन वस्तुतः तत्र सिद्धांजनम वर्तते सिद्धांजन परिमलः अस्ति तम धारयति। अत्र चतुर्थ पादे अपहनुति अलंकारः वर्तते यत्र रूपकं नास्ति यतो हि वास्तवं तत्र वस्तु वर्तते चंद्रे लांछनम कलंकः तस्य वास्तवस्य वस्तुनः प्रकृतस्य वस्तुनः यत्र छल शब्देन निषेधः कृतः अस्ति और अप्रस्तुतस्य सिद्धांजन परिमलस्य तत्र आरोपः कृतः वर्तते। अतः चतुर्थ पादे अपहनुति अलंकारः प्रकृतस्य निषेधेन अप्रस्तुतस्य स्थापनं यत् भवति अप्रस्तुतस्य अभेदः आरोप्यते तत्र अपहनुति भवति। यथा न इदं नभः नास्ति अपितु नेदं नभः मंडलम अंबुराशि नेदं नभो मंडलम अंबुराशि वर्तते समुद्रः वर्तते एवं रीत्या अपहनुत्यलंकारे आगच्छति। तर्हि लांछनस्य व्याजेन सिद्धांजन परिमलम कुत्र अस्ति सिद्धांजन परिमलम तो चंद्र मुद्रा कपाले न्यस्तम यत् वर्तते स्थापितम। एवं ज्योत्स्ना भस्मनः ज्योत्स्ना रूपस्य भस्मनः लेपनेन धवला तारका रूपाणि अस्थीनि धारयन्ति अंतर्धान प्रिया चंद्र रूपे मुद्रा कपाले स्थापितं कलंकस्य व्याजेन स्थितं सिद्धांजन चूर्णं धारयन्ति इयम् एषा पुरः विद्यमाना रात्रिका पालिकी अस्माद्वीपात् अन्यद्वीपं व्रजति इति यत्र वर्णितम् अस्ति। अत्र उपमेयभूताः ये पदार्थाः सन्ति ते आरोप विषयाः सन्ति। रात्रिः अस्ति अंगीभूता अंगिनी वर्तते रात्रिः रात्रेः अंगानि कानि कानि सन्ति तो ज्योत्स्ना तारकाः चंद्रः चंद्रगतः कलंकः एते रात्रेः अंगभूताः। रात्रेः अंगम वर्तते चंद्रः और चंद्रस्य अंगम च वर्तते कलंकः। तो कलंक विशिष्टः चंद्रः रात्रेः अंगभूतः। एवं एते आरोप विषयाः सन्ति अर्थात उपमेयानि सन्ति उपमेय पदार्थाः एते सन्ति उपमेयाः। अत्र आरोपः वर्तते कापालिक्याः अर्थात कापालिक्याः कपालधारिण्याः
योगिन्याः अभेदस्य अत्र आरोपः अस्ति। तर्हि कापालिन्याः, कापालिनी अस्ति अंगिनी अवयविनी, तस्याः अवयवाः अंगानि वा सन्ति भस्म अस्थीनि एवं मुद्राकपालं सिद्धाञ्जनम्। एवं अत्र भस्म रूपेण अंगेन, अस्थि रूपेण अंगेन, मुद्रा कपाल रूपेण अंगेन, सिद्धांजन विशिष्ट मुद्रा कपाल रूपेण अंगेन सह या अंगिनी वर्तते, अवयविनी या वर्तते, कापालिकी उपमान भूता, तस्याः अभेदः ज्योत्स्ना रूपेण अंगेन, तारका रूपेण अंगेन, लांछन विशिष्ट चंद्र रूपेण अंगेन च विशिष्टायाम अंगिन्याम रात्रौ आरोपः अस्ति, अभेदः आरोपितः अस्ति। एवं अंगैः सह कापालिक्याः अभेदस्य आरोपेण सांगम एतत् रूपकं वर्तते। अत्र अंगी बोधकः शब्दः कापालिकी शब्दः। तर्हि कपालधारिणी योगिनी यः उपमानभूतः वर्तते पदार्थः, तस्य बोधकः शब्दः कापालिकी शब्दः। एवं भस्मादयः सर्वे अपि शब्दाः कापालिक्याः अंगभूतानां भस्मादीनां वाचकाः सन्ति। तो अंगानामपि वाचकाः सर्वे शब्दाः यत्र प्रयुक्ताः। एवं अंगिन अंगिन्याः कापालिक्याश्च प्रयोगः वर्तते। एवं यत्र अंगैः अवयवैः सह अवयविनः शाब्दः अभेदः प्रतिपाद्यते, शब्देन अभेदः प्रतिपाद्यते, तत्र समस्त वस्तु विषय नामकं रूपकं भवति। अत्र कश्चित् शंकां कर्तुं शक्नोति यत् रात्रिकापालिकी इत्यत्र मयूरव्यंजकादि समासः कथं स्वीकरणीयः? उपमितं व्याघ्रादिभिः सामान्या प्रयोगे इत्यनेन उपमित समासः एव कथं न स्वीकरणीयः? उपमित समासे पूर्व पदार्थस्य प्राधान्यं भवति, पूर्व पदार्थः विशेष्यः भवति, उत्तर पदार्थः विशेषणं भवति। तर्हि अर्थः भविष्यति कापालिकी सदृशी रात्रिः द्वीपात् द्वीपं भ्रमति। तर्हि यत्र विशेष्य भूता भवति रात्रिः, किंतु यदि
मयूरव्यञ्जकादि समासः उच्यते तर्हि पूर्वपदार्थस्य प्राधान्यं नास्ति। अतः कापालिकी एव रात्रि रूपा कापालिकी, तो कापालिकी एव कर्तृत्वेन भ्रमति इति पदबोध्यायां क्रियायां अन्वेति। भ्रमण कर्तृत्वं कापालिक्याम आयाति यदा मयूरव्यञ्जकादि समासः स्वीक्रियते तदा। यदा उपमित समासः स्वीक्रियते तर्हि भ्रमण कर्तृत्वं कापालिकी सदृश रात्रौ आगच्छति। तो उभयथा यत्र समासः स्वीकर्तुं शक्यते। तर्हि तु अत्र रूपकम् अपि भवितुम् अर्हति, उपमा अपि भवितुम् अर्हति। तो यत्र द्वयोः समासयोः संभावना तत्र आलंकारिकैः स्वीकृतं यत् उपमा रूपकयोः संदेह संकरः भवति। अतः यत्र उपमा रूपकयोः संदेह संकरः स्वीकरणीयः अथवा न इति प्रश्नः भवति। कापालिक्या सदृशी रात्रिः भ्रमति अथवा रात्रि रूपा कापालिकी भ्रमति, उभयथा कर्तुं शक्यते। तर्हि संकरः संदेह संकरः स्वीकरणीयः। तो एतादृशः यः प्रश्नः भवति, अत्र शंका भवति, तस्याः निराकरणं काव्यप्रकाशकृता क्रियते अनया पंक्त्या कि अत्र पादत्रये रूपकं वर्तते। कथम अंतर्धान व्यसन रसिका इति विशेषणं दत्तं वर्तते। तर्हि अंतर्धान व्यसन रसिकात्वं यद् भवति अथवा अंतर्धान व्यसन रसिकत्व धर्मः यः वर्तते स वस्तुतः कापालिक्याः एव धर्मः अस्ति। अंतर्धान व्यसन रसिकत्वम् इति विशेषणं यदुपात्तं तस्य स्वाभाविकः अन्वयः कापालिक्याम् एव संभवति, न तु रात्रौ। रात्रेः हि अंतर्धान व्यसनं नास्ति। अतः अस्य अन्वयः तदैव संभवति यदा कापालिकी पदार्थः विशेष्यत्वेन स्वीकरणीयः। यदि तु उपमित समासः स्वीक्रियते तर्हि कापालिकी पदार्थः रात्रि पदार्थे विशेषणीभूतः भवति। अतः यः पदार्थः अन्यस्य विशेषणं भवति स पदार्थः अन्यस्य पदार्थस्य विशेष्यः भवितुं नार्हति। एक विशेषणम् एकस्य पदार्थस्य विशेषणम् अपरत्र विशेष्यत्वेन अन्वितः न भवति। तो रूपकस्य परिग्रहे स्वीकारे साधकं यत्र प्रमाणं वर्तते अंतर्धान व्यसन रसिकत्वम् अयं धर्मः आरोपितस्यैव धर्मः वर्तते।
अर्थात कापालिक्या एव धर्मः वर्तते। अतः अत्र रूपकस्य परिग्रहः कर्तव्यः। तो रूपक परिग्रहे साधकम् अस्ति इति तत्संकराशंका, अर्थात तस्य रूपकस्य उपमेयेन सह संदेह संकरस्य आशंका न कर्तव्या। यत्र तु रूपकस्य उपमायाः वा साधकस्य बाधकस्य वा पदार्थस्य सत्ता न भवति। उपमायाः साधकं रूपकस्य बाधकं, रूपकस्य साधकं उपमायाः वा बाधकं। यत्र किमपि प्रमाणं न भवति तत्रैव उपमारूपकयोः संकरः स्वीक्रियते। यथा उदाहरणम् अस्यापि अस्ति, अस्पष्टतार्थम् एतदपि आगामिनि दिने प्रतिपादयिष्यते। अद्य समयः जातः, अस्तु विरम्यते।